हरिः ओम्। श्रीगुरुभ्यो नमः। These shlokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। Srimannarayaneeyam Dashakam 38 Shloka 10. Sheshena Bhuri Phana Varita. Sheshena Bhuri Phana Varita. Sheshena Bhuri Phana Varita. Varina Atha. Varina Atha. Varina Atha. शेषेण भूरिफणवारितवारिणाथ। शेषेण भूरिफणवारितवारिणाथ। शेषेण भूरिफणवारितवारिणाथ। स्वैरं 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 प्रदर्शितपथः। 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 मणिदीपितेन। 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 स्वैरं प्रदर्शितपथो मणिदीपितेन। स्वैरं प्रदर्शितपथो मणिदीपितेन। स्वैरं प्रदर्शितपथो मणिदीपितेन। शेषेण भूरिफणवारितवारिणाथ। स्वैरं प्रदर्शितपथो मणिदीपितेन। शेषेण भूरिफणवारितवारिणाथ। स्वैरं प्रदर्शितपथो मणिदीपितेन। शेषेण भूरिफणवारितवारिणाथ। स्वैरं प्रदर्शितपथो मणिदीपितेन। त्वां धारयन्। त्वां धारयन्। त्वां धारयन्। स खलु धन्यतमः। स खलु धन्यतमः। स खलु धन्यतमः। प्रतस्थे। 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 त्वां धारयन् स खलु धन्यतमः प्रतस्थे। त्वां धारयन् स खलु धन्यतमः प्रतस्थे। त्वां धारयन् स खलु धन्यतमः प्रतस्थे। सः अयं सोऽयं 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 त्वम् ईश त्वमीश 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 मम नाशय रोगवेगान्। मम नाशय रोगवेगान्। मम नाशय रोगवेगान्। सोऽयं त्वमीश मम नाशय रोगवेगान्। सोऽयं त्वमीश मम नाशय रोगवेगान्। सोऽयं त्वमीश मम नाशय रोगवेगान्। त्वां धारयन् स खलु धन्यतमः प्रतस्थे। सोऽयं त्वमीश मम नाशय रोगवेगान्। त्वां धारयन् स खलु धन्यतमः प्रतस्थे। सोऽयं त्वमीश मम नाशय रोगवेगान्। त्वां धारयन् स खलु धन्यतमः प्रतस्थे। सोऽयं त्वमीश मम नाशय रोगवेगान्। शेषेण भूरिफणिवारितवारिणाथ। स्वैरं प्रदर्शितपथो मणिदीपितेन। त्वां धारयन् स खलु धन्यतमः प्रतस्थे। सोऽयं त्वमीश मम नाशय रोगवेगान्। शेषेण भूरिफणवारितवारिणाथ। स्वैरं प्रदर्शितपथो मणिदीपितेन। त्वां धारयन् स खलु धन्यतमः प्रतस्थे। सोऽयं त्वमीश मम नाशय रोगवेगान्। शेषेण भूरिफणिवारितवारिनाथ स्वैरं प्रदर्शितपथो मणिदीपितेन। त्वां धारयन् स खलु धन्यतमः प्रतस्थे। सोऽयं त्वमीश मम नाशय रोगवेगान्। शेषेण भूरिफणिवारितवारिनाथ स्वैरं प्रदर्शितपथो मणिदीपितेन। त्वां धारयन् स खलु धन्यतमः प्रतस्थे। सोऽयं त्वमीश मम नाशय रोगवेगान्। शेषेण भूरिफणवारितवारिनाथ स्वैरं प्रदर्शितपथो मणिदीपितेन। त्वां धारयन् स खलु धन्यतमः प्रतस्थे। सोऽयं त्वमीश मम नाशय रोगवेगान्। शेषेण भूरिफणवारितवारिनाथ स्वैरं प्रदर्शितपथो मणिदीपितेन। त्वां धारयन् स खलु धन्यतमः प्रतस्थे। सोऽयं त्वमीश मम नाशय रोगवेगान्।